यस्ते मन्यो वीधद्वज्रसायकसः ओजः पुष्यति विश्वमानुषक् मन्यरिन्द्रो मन्यरेवास देवो मन्यर्होता वरुणो जातवेदाः मन्यं विष ईडते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभी मन्यो तव सस्तवीयान्तपसा युजा विजहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्याभरात्वन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमातिषाहः विश्वचर्षणिः सहोरिः सहा वानस्मास्वोजः पृतना सुधेहि अभागः सन्नपपरेतो अस्मितवक्रत्वात् विषस्य प्रचेतः तन्त्वामन्यो अक्रतुर्जीहीळाहं स्वातनोर्बलदेयायमेहि अयन्ते अस्म्युपमे ह्यर्वाङ् प्रतिचीनः सहुरे विश्वधायः मन्यो वज्रिन्नभिमामावृत्स्वहना वदस्योऽङ्ृतबोध्यापेः अभिप्रेहि दक्षिणतो भवा मेधा वृत्राणि जङ्घना बभूरि जुहोमी ते धरुणम् मध्वो अग्रमुभा ऊपांशुप्रथमापि वाव त्वया मन्यो सरथमारुजन्तो हर्षमाणासोधृषिता मरुत्वः जिग्मेष व आयुधा संशिषा आना अभिप्रयन्तु नरो अग्निरूपाः अग्निरिव मन्यो त्विषितः सहस्वसेनानीर्नः सहुरे हूत एधि हत्वाय शत्रून् विभजस्व वेद ओजो मिमानो विमृधो नुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन्मृणन् प्रमृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारो रुद्रे वशी वशन्नयस एकजत्वम् एको बहूनामसि मन्यवीळितो विषम् विषंयुधये संशीषाधि अकृत्तरुक्त्वया आयुजा वयम् द्युमन्तम् घोषम् विजयाय कृण्महे विजेशकृदिन्द्र इवानवब्रवोऽस्माकम् मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्संयत आबभूथ आभूत्या सहजा वज्रसायकसहो बिभर्ष्यभिभूत उत्तरम् क्रत्वा आनो मन्यो सह मेद्येधि महाधनस्य पुरुहूत संसृजि संसृष्टम् धनमुभयम् समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्युः धियम् दधानाहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् ॐ हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम्